పద్మోద్భవ పాహి అల
अजायत ये प्रजाकामा इति प्रजाकामाः पशुकामा इति पशुकामाः स्युः ते एताः आसीरन्नु प्रेति एवा जायन्ते प्रजयेति प्राजया पशुभिः इयं वै अक्षुध्यतु सा एतां विराजमिति विराजम् अपश्यतु ताम् आत्मन्नु धित्वा अन्नाद्यमित्यन्ना वर्षतिः वनस्पतिनो प्रजामिति प्राजां पशूनु तेन अवर्धत सा जेमानं महिमानम् अगच्छतु ये एवं विद्वागं सह एताः आसते विराजमिति विराजम् एव आत्मन्नु धित्वा अन्नाद्यमित्यन्ना अद्यम् अवेति रुन्धते वर्धन्ते प्रजयेति प्राजया पशुभिरिति पशुभिः जेमानं महिमानं गच्छन्ति ज्योतिः अतिरात्र इत्यतिरात्रः सुवर्गस्येति सुभागस्य लोकस्य अनुख्यात्या इत्यनुख्यात्यै पृष्ठः षडः इति षटो अहः षटो वै ऋतवः षटो पृष्ठानि पृष्ठैः एव ऋतून् अन्वारोहन्ति इत्यनु आरोहन्ति ऋतुभिरित्यऋतुभिः संवत्सरमिति संवत्सरं ते संवत्सर इति संवत्सरे एव प्रतीति तिष्ठन्ति त्रयस्त्रिगुंशादिति त्रयः त्रिगुंशात् त्रयस्त्रिगुंशमिति त्रयः त्रिगुंशम् उपेति यन्ति यज्ञस्य सन्तत्या इति सन्तत्यै अथो इति प्रजापति त्रयः त्रिगुंशः प्रजापतिः एव एति रभन्ते प्रतिष्ठित्या इति प्रतिष्ठित्यै त्रिणव इति त्रिनवः भवति विजित्या इति विजित्यै एकविगुंश इत्येकाविगुंशः भवति प्रतिष्ठित्या इति प्रतिष्ठित्यै अथो इति रुचम् एव आत्मन्नो तथते त्रिवृदिति त्रिवृतु अग्निष्टुदित्यग्निस्तुतो भवति पाप्मानम् एव तेन निरति दहन्ते अथो इति तेजः वै त्रिवृदिति त्रिवृतु तेजः एव आत्मन्नो दहते पंचदश इति पंचादशः इन्द्रस्तोम इति इन्द्रास्तोमः भवति इन्द्रियम् एव अवेति रुन्धते सप्तदश इति सप्तादशः भवति अन्नाद्यस्येच्चन्नाद्यस्य अवरुद्ध्या इत्यवरुद्ध्यै अथो इति प्रेति एव तेन जायन्ते एकविगुंश इत्येकाविगुंशः भवति प्रतिष्ठित्या इति प्रतिष्ठित्यै अथो इति रुचम् एव आत्मन्नो दहते चतुर्विगुंश इति चतुर्विगुंशः भवति चतुर्विगुंशतिरिति चतुर्विगुंशतिः अर्धमासा इत्यर्थमासाः संवत्सर इति संवत्सरः संवत्सर इति संवत्सरः सुवर्ग इति सुभागः लोकः संवत्सर इति संवत्सरे एव सुवर्ग इति सुभागे लोके प्रतीति तिष्ठन्ति अथो इति एषः वै विषुवान् इति विषुवान् विषुवन्त इति विषुवन्तः भवन्ति ये एवं विद्वागं सह एताः आसते चतुर्विगुंशादिति चतुर्विगुंशात् पृष्ठानि उपेति यन्ति संवत्सर इति संवत्सरे एव प्रतिष्ठायेति प्रतिष्ठाय अभ्यारोहन्ति इत्यपि आरोहन्ति त्रयस्त्रिगुंशादिति त्रयः त्रिगुंशात् त्रयस्त्रिगुंशमिति त्रयः त्रिगुंशम् उपेति यन्ति त्रयस्त्रिगुंशदिति त्रयः त्रिगुंशतो वै देवताः देवतासु एव प्रतीति तिष्ठन्ति प्रणव इति त्रिनवः भवति इमे वै लोकाः प्रणव इति त्रिनवः येषु एव प्रतीति तिष्ठन्ति तौ एकविगुंशादित्येकाविगुंशौ भवतः प्रतिष्ठित्या इति प्रतिष्ठित्यै अथो इति ऋचम् एव आत्मन्नो दधते बहवः षोडशिनः भवन्ति तस्मात् बहवः प्राजासु वृषाणः यत् एते स्तोमाः यतिशक्ता इति अतिशक्ताः भवन्ति तस्मात् इयम् ओषधिभिरित्यौषधिभिः वनस्पतिभिरित्यवनस्पतिभिः यतिशक्तेति अतिशक्ता इति अतिशज्यन्ते प्रजयेति प्राजया पशुभिरिति पशुभिः ये एवं विद्वागं सह एताः आसते अक्लिप्ताः वै एते सुवर्गमिति सुभागं लोकं यन्ति उचावचानुः स्तोमानो उपयन्ति च्युपायन्ति यतो एते ऊर्ध्वाः क्लिप्ताः स्तोमाः भवन्ति क्लिप्ताः एव सुवर्गमिति सुभागं लोकं यन्ति उभयोः एभ्यः लोकयोः कल्पते त्रिगुंशतु एताः त्रिगुंशदक्षरेति त्रिगुंशतु अक्षरा विराटिति वीराटु अन्नं विराटिति वीराटु विराजेति वीराजा एव अन्नाद्यमित्यन्नाद्यं नवेति रुन्धते अतिरात्रादित्यपि रात्रौ अभितः भवतः अन्नाद्यस्येत्यन्ना परिगृहीत्या इति परिगृहीत्यै प्रजापतिरिति प्रजापतिः सुवर्गमिति सुभागं लोकम् ऐतूतं देवाः येन येनेति येन येनाच्छन्दसा अनुप्रेति अयुञ्चता तेन आप्नुवन्नो ते एताः द्वात्रिंशतं रात्रिः अपश्यन्नु द्वात्रिंशदक्षरेति द्वात्रिंशत् अक्षरः प्रजापतिरिति प्रजापतिः स्वेन एता छन्दसा प्रजापतिरिति प्रजापतिम् आवाह्यारुह्येति आरुह्या सुवर्गमिति सुभागं लोकम् आयन्नु ये एवं विद्वागं सह एताः आसते द्वात्रिंशत् एताः द्वात्रिंशदक्षरेति द्वात्रिंशत् अक्षरः अनुष्ठिगित्यनौस्तु अनुष्ठुमयित्यानुस्तुभः प्रजापतिरिति प्रजापतिः स्वेन एता छन्दसा प्रजापतिरिति प्रजापतिम् आवाह्यं गच्छन्ति मनुष्यस्य सुवर्ग इति सुभागः लोकः द्वात्रिंशत् एताः द्वात्रिंशदक्षरेति द्वात्रिंशत् अक्षरः अनुष्ठिगित्यनौस्तुवाक अनुष्ठिगित्यनौस्तु सर्वाम् एवावाचनम् आप्नुवन्ति सर्वे वाचः पठितारः भवन्ति सर्वे हि श्रियं गच्छन्ति ज्योतिः गौः आयुः इति त्रिजः
त्रि अहाः भवन्ति इयं पावा ज्योतिः अन्तरिक्षं गौः असौ आयुः इमान् एव लोकामभ्यारोहन्ति इत्यपि आरोहन्ति अभिपूर्वमित्यभिपूर्वम् यः इति त्रि अहाः भवन्ति अभिपूर्वमित्यभिपूर्वम् एव सुवर्गमिति सुभागं गौम् अभ्यारोहन्ति इत्यपि आरोहन्ति भ्रातरसन्तराभ्यामिति भ्रातरसन्तराभ्यां यन्ति इयं पापा रथन्तरमिति रथन्तरम् असौ बृहदु आभ्यां देवायन्ति अथो इति अनयोः एवा प्रतीति तिष्ठन्ति एते इति वै यज्ञस्य अञ्जसायनी इत्यञ्जसा अयनी श्रुति इति ताभ्याम् एवा सुवर्गमिति सुभागं लोकं यन्ति पराञ्चः एते सुवर्गमिति सुभागं लोकम् अभ्यारोहन्ति इत्यपि आरोहन्ति एवाचः त्र्यहादिति त्रियहायन्ति प्रत्यङ्गोत्रियः इति त्रियः भवति प्रत्यवरोक्षा इति प्रति अवरोक्षै अथो इति प्रतिष्ठित्याय प्रतिष्ठित्यै उभयोः लोकयोः अर्ध्वाउदिति तिष्ठन्ति त्रिविंशतु एताः तासां याः त्रिविंशतक्षरेति त्रिविंशतक्षरः विराडिति वीराटु अन्नं विराडिति वीराटु विराजेति वीराजा एव अन्नाद्यमित्यन्नाद्यम् अवेति रुन्धते ये इति द्वे इति अहोरात्रे इत्यहः रात्रे एव ते इति उभागं लोकं यन्ति अतिरात्राविद्यति रात्रौ अभितः भवतः परिगृहीत्यामिति परिगृहीत्यै द्वे इति वावा देवसत्रे इति देवासत्रे द्वादशाः इति द्वादशाः च एव त्रयस्त्रिविंशतः इति त्रयस्त्रिविंशतु अहः च ये एवं दिक्पागुंसः त्रयस्त्रिविंशतःमिति त्रयस्त्रिविंशतु अहमासरे साक्षादिति साक्षात् देवताः अभ्यारोहन्ति इत्यभि आरोहन्ति यथा खलु वै श्रेयानो अभ्यारोह इत्यभि आरुहा कामयते तथा करोति यदि अपतिच्छति इत्यपातिच्छति पापीयात् भवति न अपतिच्छति इत्यपातिच्छति सदृङ्गिति सादृङ्गुये एवं विद्वागुंसः त्रयस्त्रिविंशतः त्रयस्त्रिविंशतु अहम् आसते वीति पाप्मना भ्रातृव्येन एति वर्तन्ते अहराज इत्यः भाजः वै देवाः अग्रे एति अहरन्तु अहः एकः अभजता अहः एकः ताभिः वै ते प्रबाहुजिति प्राबाहु आद्भवन्तु ये एवं विद्वागुंसः त्रयस्त्रिविंशतः विति त्रयस्त्रिविंशतु अहम् आसते एव प्रबाहुजिति प्राबाहु अर्भवन्ति सर्वे ग्रामणे यवति ग्रामाणि यन्त्रेति आप्नुवन्ति पञ्चाः अर्धवः संवत्सर इति संवत्सरः अर्धषु एव संवत्सर इति संवत्सरे तिष्ठन्ति अथो इति पञ्चाक्षरेति पञ्चाक्षरः पन्तिः पान्तः यज्ञः यज्ञम् एव अवेति रुन्धते त्रीणि आश्विनानि भवन्ति त्रयः इमे लोकाः येषु एव लोकेषु प्रतीति तिष्ठन्ति अथो इति त्रीणि वै इन्द्रियाणि तानि एव अवेति रुन्धते विश्वजिदिति विश्वाजितु भवति अन्नाद्यस्येत्यन्नाद्यस्यावरुद्ध्या इत्यवारुद्ध्यैः सर्वपृष्ठ इति सर्वापृष्टः भवति सर्वस्याभिजित्या इत्यभिजित्यैः पादु वै द्वादशाः इति द्वादशाः पुरस्तात् द्वादशाहमिति द्वादशाम् उपेतिरित्युपा इयुः अनाप्तां वाचम् उपेति इयुः उपदासुकेत्युपादासुका येषां वाक्स्यात् उपरिष्टात् द्वादशाहमिति द्वादशाम् उपेति यन्ति आप्ताम् एवा वाचम् उपेति यन्ति तस्मात् उपरिष्टात् वाचा वदामः अवान्तरमित्यवान्तरं वै दशरात्रेणेति दशरात्रेण प्रजापतिरिति प्रजापतिः प्रजा इति प्राजा असृजता यतु दशरात्र इति दशरात्रः भवति प्रजा इति प्राजाः एवानुसृजमानाः सृजन्ते एतां वै उदङ्काश उल्पायनः सत्रस्यारुद्धिं यतु दशरात्र इति दशरात्रः भवति सत्रस्यारुद्धैः अथो इति यतु एवा पूर्वेषु अहस्मिञ्जः सुविदोमेति लोमा क्रियते तस्या एव एषा शान्तिः यदीका इति द्वि अधिकाः वै एताः रात्रयः यजमानाः निष्पजितिति निष्पादितो सः अतिरात्रेणेति रात्रेण पूर्वाः षोडश सः अतिरात्रेणेत्यपि रात्रेण उत्तरा इत्युत्तराः षोडश ये एवं विद्वागुंसः त्रयस्त्रिविंशतःमिति त्रयस्त्रिविंशतः आसते येषां विरीवेति द्वि अधिका प्रजेति प्राजा जायते रात्रा विद्यति रात्रौ अभितः भवतः परिगृहीत्यायति परिगृहीत्यैः आदित्याः अकामयन्ता सुवर्गमिति सुभागं लोकम् इयामा इति ते सुवर्गमिति सुभागं लोकं नाप्रेति अजानन्नो न सुवर्गमिति सुभागं लोकम् आयन्नो ते एतं षट्त्रिविंशद्रात्रमिति षट्त्रिविंशद्रात्रम् अवश्यन्नो तम् एति आरन्नो तेन अयजन्ता ततः वै ते सुवर्गमिति सुभागं लोकं प्रेति अजानन्नो सुवर्गमिति सुभागं लोकम् आयन्नो ये एवं विद्वागं सः षट्त्रिविंशद्रात्रमिति षट्त्रिविंशद्रात्रम् आसते सुवर्गमिति सुभागम् एव लोकं प्रेति जानन्ति सुवर्गमिति सुभागं लोकं यन्ति ज्योतिः इत्यपि रात्रः भवति ज्योतिः एव पुरस्तात् रथते सुवर्गस्येति सुभागस्य लोकस्य अनुख्यात्यादित्यरोक्षात् शरः इति षटो अहाः भवन्ति षटो वै ऋतवः ऋतुषु एव प्रतीति तिष्ठन्ति चत्वारः भवन्ति चतस्रः दिशः दिक्षु एव प्रतीति तिष्ठन्ति असत्रं वै एतत् यत् अछन्दोममित्यछन्दः मम यत् छन्दोमा इति छन्दः
भवन्ति तेन सत्रं देवताः एव पृष्ठैः बृहते पशूलछन्दो मयिरिति छन्दः मयि ओजः वै वीर्यं पृष्ठानि पशवः छन्दो वा इति छन्दः माह ओजसि एवा वीर्ये पशुषु प्रतीति तिष्ठन्ति रात्र इति षट्रिकंशतु रात्रः भवति षट्रिकंशदक्षरे षट्रिकंशतु अक्षरः बृहती बारहकाः पशवः बृहत्या एवा पशूव अतेति रुन्धते बृहती छन्दसा स्वाराज्यपति स्वाराज्यम् आश्रिताश्रिवते स्वाराज्यपति स्वाराज्यम् ये एवं विद्वांसः षट्रिकंशत्रात्रमिति षट्रिकंशतु रात्रम् आसने सुवर्गमिति सुभागम् एवालोकं यन्ति अतिरात्रादित्यति रात्रौ अतितः भवतः सुवर्गस्येति सुभागस्य लोकस्य परिगृहीत्यादिति परिगृहीत्यै वसिष्ठः हतपुत्रैति हता पुत्रः अभीति सौदासारुभरेयम् इति सः एतम् एकस्मान्नपञ्चाशदित्येकस्मात् पञ्चाशत् अपश्यतु तम् एति आहरतु तेन यजतातः वै सः अविन्दतामिति प्राजाम् अभीति सौदासार अभवतु ये एतम् विद्वागं सः एकस्मान्नपञ्चाशदित्येकस्मात् पञ्चाशम् आसते विन्दन्ते प्रजामिति प्राजाम् अभीति भ्रातृव्यान् भवन्ति प्रजः त्रिवृत इति त्रिवृतः स्तोमा इत्यग्निः स्तोमाः वज्रस्य एतामुखं समितिष्यन्ति दशा पञ्चदशा इति पञ्चादशाः भवन्ति पञ्चदश इति पञ्चादशः वज्रः वज्रम् एवा भ्रातृव्येभ्यः प्रेति हरन्ति षोडशीमतिति षोडशीमतु दशमः भवति वज्रे एवा वीर्यं दधति द्वादशा सप्तदशा इति सप्तादशाः भवन्ति अन्नाद्यस्यावरुद्धा इत्यपारुद्ध्यै इति प्रेति एवा वैः जायन्ते पृष्ठः षडः इति षडु अहः भवति षडु वै ऋतवः षडु पृष्ठानि पृष्ठैः एवा ऋतूरान्वारोहन्ति आरोहन्ति अर्कभिरिचिरतुभिः संवत्सरमिति संवत्सरं ते संवत्सर इति संवत्सरे एवा प्रतीति तिष्ठन्ति द्वादशा एकविंशा इत्येकाविंशाः भवन्ति प्रतिष्ठित्या इति प्रतिष्ठित्यै अतो ईर्जम् एव आत्मनो दधते बहवः षोडशिनः भवन्ति विजित्या इति विजित्यै षडु आश्विनानि भवन्ति षडु वै ऋतवः ऋतुषु एवा प्रतीति तिष्ठन्ति ऊनातिरिक्ता इत्यूनातिरिक्ताः वै एवाः रात्रजः ऊनाः तदु एकस्यैना पञ्चाशत् अतिरिक्ता इत्यतिरिक्ताः तदु भूयसी अष्टाचत्वारिंशत् इत्यष्टाचत्वारिंशतः ऊनादु च खलु वै अतिरिक्तादित्यतिरिक्ता तु च प्रजापतिरिति प्रजापतिः प्रेति अजायता ये प्रजाकामा इति प्रजाकामाः पशुकामा इति पशुकामाः स्युः ते एताः आसीरन्तु प्रेति एवा जायन्ते प्रजयेति प्राजयाः पशुभिरिति पशुभिः वै राजः वै एषः यज्ञः यतु एकस्मान्नपञ्चाश इत्येकस्मात् पञ्चाशः ये एतं विद्वांसः एकस्मान्नपञ्चाशमित्येकस्मात् पञ्चाशम् आसते विराजमिति विराजम् एवागच्छन्ति अन्नादाः भवन्ति अतिरात्रादित्यति रात्रौ अतितः भवतः अन्नाद्यस्येत्यन्नाद्यस्य परिगृहीत्या इति परिगृहीत्यै संवत्सरायेति संवत्सराया दीक्षिष्यमाणाः एकाष्टकायादित्येका अष्टकायां दीक्षेरन्तु एषा वै संवत्सरस्येति संवत्सरस्य पत्नी यदेकाष्टकेत्येका अष्टका एतस्यां वै एतां रात्रिं वसति साक्षादिति साक्षात् एवा संवत्सरमिति संवत्सरम् आरभ्येत्यारभ्य दीक्षन्ते आर्तं वै एते संवत्सरस्येति संवत्सरस्य दीक्षन्ते ये एकाष्टकायादित्येका अष्टकायां दीक्षन्ते अन्तनामानादित्यन्तानामानौ अर्तु इति भवतः यस्तपति अस्तं वै एते संवत्सरस्येति संवत्सरस्य दीक्षन्ते ये एकाष्टकायादित्येका अष्टकायां दीक्षन्ते अन्तनामानादित्यन्तानामानौ अर्तु इति भवतः फल्गुनी पूर्णमास इति फल्गुनी पूर्णमासे दीक्षेरन्तो मुखं वै एतत् संवत्सरस्य पूर्णमास इति फल्गुनी पूर्णमासः बुधः एव संवत्सरमिति संवत्सरम् आरभ्येत्यारभ्य दीक्षन्ते तस्य एका एव निर्येति निहीयायतु साम्ये चैति साम्येध्ये विषुवानिति विषुवानु सम्पद्यत इति सम्पद्यते पूर्णमास इति चित्रा पूर्णमासे दीक्षेरन्तो मुखं वै एतत् संवत्सरस्येति संवत्सरस्य यतु चित्रा पूर्णमास इति चित्रा पूर्णमासः बुधः एव संवत्सरमिति संवत्सरम् आरभ्येत्यारभ्य दीक्षन्ते तस्य नाकाचना निर्येति निहीया भवति चतुरः इति चतुः अहे पुरस्तारु पौर्णमास्या इति पौर्णमास्यै दीक्षेरन्तो तेषाम् एकाष्टकायामित्येका अष्टकायां त्रयः समिति पद्यते एतेन एकाष्टकामित्येका अष्टकामा चम्पटौ कुर्वन्ति तेषां पूर्वपक्ष इति पूर्वपक्षे सुत्या समिति पद्यते पूर्वपक्षमिति पूर्वपक्षं मासाः अभिसमिति पद्यन्ते एते पूर्वपक्ष इति पूर्वपक्षे उदिति तिष्ठन्ति ता उत्तिष्ठत इत्यनुतिष्ठतः ओषधयः वनस्पतयः अनुदिति तिष्ठन्ति तान् कल्याणी
कीर्तिः अनु उदिति तिष्ठति अरात्सुः इमे यजमानाः इति तनु अन्विति सर्वे राघुवन्ति सुवर्गमिति सुभागं वै एते लोकं यन्ति ये सत्रम् उपयन्तीत्युपायन्ति अभीति इन्द्रते एवा दीक्षाभिः आत्मानं श्रपयन्ते वसद्भिरित्युपसतुभिः द्वाभ्यां लोमावेति जन्ति द्वाभ्यां पचं द्वाभ्याम् असुरूपाभ्याम् आगुंसन् द्वाभ्याम् अस्सी द्वाभ्यां मज्जानम् आत्मदक्षिणमित्यात्मा दक्षिणं वै सत्रम् आत्मानम् एवा दक्षिणां वीत्वा सुवर्गमिति सुभागं लोकं यन्ति शिखाम् अनुप्रेति भवन्ते अर्ध्यै अतो इति रघीयागुंसः सुवर्गमिति सुभागं लोकम् अयामा इति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति रात्र इति रात्रः परमः यज्ञक्रतूनामिति यज्ञक्रतूनां कस्मादूरं प्रथमम् उपेति यन्ति इति एततु वै अग्निष्टोममित्यग्निस्तोमं प्रथमम् उपेति यन्ति अथा उच्यम् अथा षोडशिनम् अथा रात्रमित्यति रात्रम् अनुपूर्वमित्यनुपूर्वम् एव एतत् यज्ञक्रतूनिति यज्ञक्रतून् उपेत्येत्युपायित्यातान् आलभ्येत्यालभ्य परिगृह्येति परिगृह्य सोमम् एव एतत् पिबन्तः आसते ज्योतिष्मन्तं प्रथमम् उपेति ज्योतिष्टोममिति ज्योतिः स्तोमं प्रथमम् उपेति यन्ति ज्योतिष्टोममिति ज्योतिः स्तोमः वै स्तोमानां मुखं मुखतः एव स्तोमानो प्रेति युञ्जते ते सद्विस्तुतायुधि संस्तुताः विराजमिति विराजम् अभिसमिति पद्यन्ते इति चारुचौ अतीति रिच्येते इति एकया गौः अतिरिक्तैत्यति रिक्तः एकया आदिरूढः सुवर्ग इति सुभागः वै लोकः ज्योतिः विराजमिति विराजम् सुवर्गमिति सुभागम् एवातेन लोकं यन्ति रथन्तरमिति रथन्तरं दिवा भवति रथन्तरमिति रथन्तरं नक्तम् इति आहुः ब्रह्मवादिन इति ब्रह्मवादिनः तेन ततु अजामि इति सौपदं तृतीयसपन इति तृतीयासपदे ब्रह्मसापदिति ब्रह्म ततो मध्यतः दधति विधृत्या इति विधृत्यै तेन अजामि ज्योतिष्टोममिति ज्योतिः स्तोमं प्रथमम् उपेति यन्ति अस्मिन् एव तेन लोके प्रतीति तिष्ठन्ति गोष्टोममिति गोस्तोमं द्वितीयम् उपेति यन्ति अन्तरिक्षे एव तेन प्रतीति तिष्ठन्ति आयुष्टोममित्यायुः स्तोमं तृतीयम् उपेति यन्ति अमुष्मिन्नो एव तेन लोके प्रतीति तिष्ठन्ति इयं वा ज्योतिः अन्तरिक्षं गौः असौ आयुः यत् एतान् स्तोमानो उपयन्तीत्युपायन्ति येषु एव ततो लोकेषु सकृणः प्रतितिष्ठन्त इति प्रतितिष्ठन्तः यन्ति ते सकृतुरायुधसंस्तुताः विराजमिति विराजम् अभिसमिति पद्यन्ते इति चारुचौ अतिरिच्येते इति एकया गौः अतिरिक्तैत्यतिरिक्तः एकया आयुः ऊनः सुवर्ग इति सुभागः वै लोकः ज्योतिः ऊर्ध्वविराट् विराट् ऊर्जम् एवामेति रुन्धते तेनार्थिम् एति अर्च्छन्ति अक्षोतुकाः भवन्ति क्षुत्संवादाय दिक्षतो संवादाः इवानि सत्रिणः अग्निष्टोमा विद्यग्ने स्तोमो अवितः प्रथि इति प्रावीतौ पक्षाः पक्षेनभ्यं ततु तत् एततु परियदिति परियतु देवचक्रमिति देवाचक्रं यतु एतेन शतहेनेति षटु अहेनायन्ति देवचक्रमिति देवाचक्रम् एवा समारोह समिति अष्टवते षडहेनेति षटु अहेनायन्ति षटु वै अर्धः अर्धुषु एव प्रतीति तिष्ठन्ति उभयतो ज्योतिषेत्युभयतः ज्योतिषा यन्ति उभयतः एव सुवर्ग इति सुभागे लोके प्रतितिष्ठन्तः यन्ति द्वौ षडः इति षटु अहौ भवतः तानि द्वादशानि समिति पद्यन्ते द्वादशः वै पुरुषः इति सख्यौ द्वौ बाहु इति आत्मा च शिरः च चत्वारि अङ्गानि स्थलौ द्वादशौ तत् पुरुषम् अन्विति वर्तन्ते इति पर्यावर्तन्ते षडः इति षटु अहाः भवन्ति तानि अष्टादशेत्यष्टादशानि समिति पद्यन्ते नव अन्यानि नव वै पुरुषे प्राणा इति प्राणाः तत् प्राणानिति प्राणान् पर्यावर्तन्त इति पर्यावर्तन्ते चत्वारः षडः इति षटु अहाः भवन्ति तानि चतुर्विंशतिरिति चतुर्विंशतिः अहानि समिति पद्यन्ते चतुर्विंशतिरिति चतुर्विंशतिः इत्यर्थमासाः संवत्सर इति संवत्सरः तत् संवत्सरमिति संवत्सरम् अन्विति पर्यावर्तन्त इति पर्यावर्तन्ते अप्रतिष्ठित इत्यप्रतिष्ठितः संवत्सर इति संवत्सरः इति खलु वै आहुः वर्षीयान् प्रतिष्ठाया इति प्रतिष्ठायाः इति एतावत् वै संवत्सरस्येति संवत्सरस्य ब्राह्मणं यावत् मासः मासीति मासी एव प्रतिष्ठन्त इति प्रतिष्ठन्तः यन्ति मेषः पापचति भवतु लोहितग्रीवैतु लोहिताग्रीवः छागैः मलिः वृज्यापर्णः ब्रह्मणा लक्षः मेघेनान्यग्रोधः चमसैः उदुम्बरः ऊर्जा गायत्री चन्द्रोरिति चन्द्राभिः स्तोमैः अवन्तीः सा अवन्तीः त्वा अवन्तु प्रियं त्वा प्रियाणां वसिष्ठम् आप्यानां निधीनामिति निधीनां त्वा निधिपतिमिति निधिपतिं हवामहे वसो इति मम
पूर्याभ्यः स्वाहा कुल्याभ्यः स्वाहा विकर्याभ्यैति विकर्याभ्यः स्वाहा वज्राभ्यः स्वाहा कन्याभ्यः स्वाहा हृदयाभ्यः स्वाहा सूर्याभ्यः स्वाहा सरस्याभ्यः स्वाहा वैशन्तीभ्यः स्वाहा पर्वल्याभ्यः स्वाहा वर्ष्याभ्यः स्वाहा अवर्ष्याभ्यः स्वाहा ह्रादुनीभ्यः इति ह्रादुनीभ्यः स्वाहा विश्वाभ्यः स्वाहा स्यन्दमानाभ्यः स्वाहा स्थावराभ्यः स्वाहा नादेजीभ्यः स्वाहा सैन्धवीभ्यः स्वाहा समुद्रीयाभ्यः स्वाहा सर्वाभ्यः स्वाहा अभ्ययिच्यतुभ्यः स्वाहा वहन्तीभ्यः स्वाहा परिवहन्तीभ्य इति परिवहन्तीभ्यः स्वाहा समन्तमिति समन्तं वहन्तीभ्यः स्वाहा शीघ्रं वहन्तीभ्यः स्वाहा शीघ्रं वहन्तीभ्यः स्वाहा उग्रं वहन्तीभ्यः स्वाहा भीमं वहन्तीभ्यः स्वाहा अम्भोभ्यैत्यम्भवाभ्यः स्वाहा नभोभ्यैतनभाभ्यः स्वाहा महोभ्यैति महाभ्यः स्वाहा सर्वस्मै स्वाहा यः अर्वन्तं जिघागुं सतीतम् अभीति अमीति वरुणः परामत्तः परः स्वाहं च त्वं च वृत्रहन्निति वृत्रहन्नु समिति बभूवा सनिभ्यैति सनीभ्यः अरातीवाचितु अद्रिवैत्यद्रिवान्विति नवो शूरामगं सतैः भद्राः इन्द्रस्य रातयः अवीति कर्ता इन्द्राभूः अनाज्मन्दुनाते विद्यतु महिमानं रजागुंसि स्वेनाहि वृत्रं शवसा च कर्ता नाशत्रुः अन्तं विविदतु युधाते नमः राज्ञे नमः वरुणाय नमः अश्वाय नमः प्रजापतये इति प्रजापतये नमः अधिपतये इत्यधिपतये अधिपतिरित्यधिपतिः असि अधिपतिमित्यधिपतिं मा कुरु अधिपतिरित्यधिपतिः अहं प्रजानामिति प्राजानां भूयासं मां धेहि पयि धेहि उपाकृतायेत्युपाकृताय स्वाहा आलब्धायेत्यालब्धाय स्वाहा हुताय स्वाहा मयो भूरिति मयः भूः वातः अवीति वातु उस्राः ऊर्जस्वतीः ओषधीः येति विशन्तां पीवस्वतीः जीवधन्या इति जीवाधन्याः पिबन्तु अवसाय पद्वत इति पतुपते रुद्रामृडायाः सरूपा इति सारूपाः विरूपा इति विरूपाः एकरूपा इत्येकरूपाः यासाम् अग्निः इष्ट्या नामानि वेदायाः अङ्गिरसा तपसा इह चक्रुहुताभ्यः पद्यन्यामही शर्मा यच्छायाः देवेषु सर्वं मययन्तायासां सोमः विश्वा रूपाणि वेदाः अस्मभ्यमित्यस्माभ्यं वयसा पिन्दमानाः प्रजापतिरिति प्रजापतिः इन्द्रागोष्ठ इति गोष्ठेरिः प्रजापतिरिति प्रजापतिः मह्यं वेतारवाणः विश्वैः देवैः पितृभिरिति पितृभिः संविधान इति संविधानः शिवाः सतीः रूपेति नः गोष्ठमिति गोष्ठमेति अकः तासां वयं प्रजयेति प्राजया समिति सतेमा इहा धृतिः स्वाहा इहा विधृतिरिति विधृतिः स्वाहा इहा रन्तिः स्वाहा इहा रमतिः स्वाहा महीं ऊस्विति सुत्रामाणमिति सूत्रामाणम् किं स्वितु आसीतु पूर्वचित्तिरिति पूर्वाचित्तिः किं स्वितु आसीतु बृहतोयः किं स्वितु आसीतु पिशङ्गिला किं स्वितु आसीतु पिरिप्पिला द्योः आसीतु पूर्वचित्तिरिति पूर्वाचित्तिः अश्वः आसीतु बृहतोयः रात्रिः आसीतु पिशङ्गिला हरिः आसीतु पिरिप्पिला कः स्वितु एकाकी चरति कः ऊस्वितु जायते पुरः किं स्वितु हिमस्याभेषजं किं स्वितु आपपनमित्यापपनं महतु सूर्यः एकाकी चरति चन्द्रमाः जायते पुनः अग्निः हिमस्याभेषजं भूमिः आवपनमित्यापनं महतु पृच्छामि त्वापरम् अन्तं पृथिव्याः पृच्छामि त्वा भुवनस्यानाभिं पृच्छामि त्वा पृष्ठः अश्वस्य रेतः पृच्छामि वाचः परमं यो वेदिति ओमा देवीम् आहुः परम् अन्तं पृथिव्याः यज्ञम् आहुः भुवनस्यानाभिं सोमम् आहुः पृष्ठः अश्वस्य रेतः ब्रह्म एव वाचः परमं यो वेदिति ओमा अन्ते अम्बाली अम्बिके नामा नयतीकः जना ससस्ति अश्वकः सुभग इति सुभगे काम्पीरवासिनी दिकाम्पीरावासिनी सुवर्ग इति सुभागे लोके सम्प्रेति ऊर्ण्वाथाम् अहम् अजानि गर्भधमिति गर्भाधम् एति त्वम् अजासि गर्भधमिति गर्भाधम् तौ सः चतुरः पदः सम्प्रेति सारयावहै वृषावाम् रेतोधा इति रेतः थाः रेतः दधातु इति सख्योः घृतं धेहि अञ्जिम् उदञ्जिमित्युत अञ्जिम् अन्विति अजायः स्त्रीणां जीवभोजन इति जीवाभोजनाय आसां विदधावन इति विदधावनः प्रियः स्त्रीणाम् अपीच्याय आसां कृष्णे लक्ष्मणि सर्दिकृतिं परावधीदिति परा अवधीतु अम्बे अम्बाली अम्बिके नामाय भरीकः जना ससस्ति अश्वकः ऊर्ध्वां येनामुदिति श्रयता तु वेदभारमिति वेदोभारं गिरौ इवाथा अस्याः मध्यं येथतां शीते वाते पुनन्द इवाम्बे अम्बाली अम्बिके नामाय भरीकः जना ससस्ति अश्वकः यतु हरिणीयवम् अतीना पुष्टं
पशु मन्यते शूद्राय वर्यजालेत्यर्याजारानापोषाय धनायति अम्बाली अम्बिके नामाय भतिकः जना ससस्ति अष्टकः इयं यका शकुन्तिका आहलमित्याहलम् इति सर्पति आहतमित्याहतं व्यभेतसः नीति जल्गुलीति ताडिका अम्बाली अम्बिके नामाय भतिकः जना ससस्ति अष्टकः माता चाते पिता चाते अग्रं वृक्षस्य रोहतः सुनामी इति ते पिता गते मुष्टिम् अतगंसयतु दधिक्रावण्ण इति दधिक्रावण्णः अकारिशं जिष्णोः अश्वस्य वाजिनः सुरभीनः मुखा करतु प्रेतिनः कारिषतु आपहि स्थामयो भुव इति मयः भुवाताः नः ऊर्जे तथा तनामहेरणाय चक्षसे यः शिवतम इति शिवातमः रसः तस्य भाजयता नः उशतीः इवा मातरः तस्मै अरं गमामा वहायस्याक्षयाय जिन्पथा आपः जनयथा च नः भूः भुवः सुवः वसवः त्वाञ्जन्तु गायत्रेण छन्दसा रुद्राः त्वाञ्जन्तु त्रैष्टुभेन छन्दसा आदित्याः त्वाञ्जन्तु जागतेन छन्दसा अपः अगमतु इन्द्रस्य तरुवं प्रियाम् एतं स्तोतः एतेन तथा पुनः अश्वम् एति वर्तयासि नः नाजीन् शाचीन् यशः ममा गव्यादयी एततु देवाः अन्नम् अत्ता एततु अन्नम् मद्धि प्रजापत इति प्रजापते युञ्जन्ति ब्रह्मम् अरुषं चरन्तं परीति तस्थुषः रोचन्ते रोचनादिति युञ्जन्ति अस्या काम्या हरि इति विपक्षसेति विपक्षसा रथे शोणा धृष्णु इति ब्रुवाहसेति ब्रुवासा कृण्वन् अकेतवे पेशः वर्याः अपेशसे समिति उषद्भिरिद्युषदुभिः अजायथाः प्राणायेति प्राणाय स्वाहा ध्यानायेति अनाय स्वाहा अपानायेत्यपानाय स्वाहा स्नानाभ्यः स्वाहा सन्तानेभ्य इति सन्तानेभ्यः स्वाहा परिसन्तानेभ्य इति परिसन्तानेभ्यः स्वाहा पर्वाभ्यः स्वाहा सन्तानेभ्य इति सन्तानेभ्यः स्वाहा शरीरेभ्यः स्वाहा यज्ञाय स्वाहा दक्षिणाभ्यः स्वाहा सुवर्गायेति सुभागाय स्वाहा लोकाय स्वाहा सर्वस्मै स्वाहा सिताय स्वाहा असिताय स्वाहा अभिहितायेत्यभिहिताय स्वाहा अनभिहितायेत्यनभिहिताय स्वाहा युक्ताय स्वाहा अयुक्ताय स्वाहा सुयुक्तायेति सुयुक्ताय स्वाहा उद्युक्तायेत्ययुक्ताय स्वाहा विमुक्तायेति विमुक्ताय प्रमुक्तायेति प्रामुक्ताय स्वाहा पञ्चते स्वाहा परिपञ्चत इति परिपञ्चते स्वाहा संवञ्चत इति संवञ्चते स्वाहा अनुवञ्चत इत्यनुवञ्चते स्वाहा उद्वञ्चत इत्युद्वञ्चते स्वाहा यते स्वाहा धावते स्वाहा स्वाहा सर्वस्मै स्वाहा प्रजवमिति प्राजवं वै एतेन यन्ति यतु दशमम् अहः पापावहि यमिति पापा अवहीयं वै एतेन भवन्ति यतु दशमम् अहः यः वै प्रजवमिति प्राजवं यदाम् अवथेन प्रतिपद्यत इति प्रतिपद्यते यः स्थानुं हन्ति यः प्रेतं नियति सः हीयते सः यः वै दशमे अहन्नु अतिवाच्य इत्यतिवाक्ये उपहन्यत इत्युपहन्यते सः हीयते तस्मै यः उपहतायेत्युपहताय व्याहेति आहातम् एवान्तारभ्येत्यनु आरभ्य अच्युते अथायः व्याहेति आह सः हीयते तस्मात् दशमे अहन्नु अतिवाच्य इत्यतिवाक्ये उपहतायेत्युपहताय नाव्युच्यमिति उच्यं खलु आहुः यज्ञस्य वै समृद्धेनेति समृद्धेन देवाः सुवर्गमिति सुभागं लोकम् आयन्नु यज्ञस्याविरुद्धेनेति अर्थेन असुरान् परेति अभावयन्नु इति यतु खलु वै यज्ञस्य समृद्धमिति समृद्धं ततु यजमानस्य यतु विरुद्धमिति विरुद्धं ततु भ्रातुर्यस्य सहायः वै दशमे अहन्नु अतिवाच्य इत्यतिवाक्ये उपहन्यत इत्युपहन्यते सः एवातीति रेचयति ते ये वाक्याः दृशीतः स्युरुते ब्रूयुः यदि तत्रानादिन्देयुः अन्तः सरसा विद्यन्तः सरसादुच्यमिति उच्यं यदि तत्रानादिन्देयुः गृहपतिनेति गृहपतिना व्युच्यमिति उच्यं ततु व्युच्यमिति उच्यम् एवाथा वै एततो सर्पराज्ञया इति सर्पराज्ञयाः द्विरित्युपे सुवन्ति इयं वै सर्पतः राज्ञी यतु वै अस्यां किञ्चार्चन्ति यतो अनुजुः इयं सर्पराज्ञीति सर्पराज्ञी ते यतु एवा किञ्चावाचा अनुजुः यतु अतोऽपि अर्चितारः ततो भयम् आत्मा अवरुध्येत्य वारुध्या
इति तिष्ठामा इति ताभि मनसा स्तुवते तेन वै अश्वरथ इत्यश्वरथानाश्मतरीरथ इत्यश्वतरीरथा सद्यः पर्याप्तुम् अर्हति मनः वै इमां सद्यः पर्याप्तुम् अर्हति मनः परिभवितुमिति परिभवितुं न ब्रह्मा वदन्ति परिमिता इति परिमिताः वै अर्चः परिमितानि परिमितानि सामानि परिमितानि परिमितानि यजुषि अथ एतस्य एवान्तः नास्ति यदु ब्रह्मा तदु प्रतिगृणप इति प्रतिगृणते चक्षिता सः प्रतिगर इति प्रतिगरः ब्रह्मवादन इति ब्रह्मावादनः वदन्ति किं बादशाहस्येति बादशाहस्य प्रथमेन अन्हारतिजां यजमानः वृन्धे इति तेजः इन्द्रियम् इति किं द्वितीयेन इति प्राणानिति प्राणानन्नाद्यमित्यन्नाद्यम् इति किं तृतीयेन इति त्रीन् इमान् लोकान् इति किं चतुर्थेन इति चतुष्पद इति चतुर्पदः पशून इति किं पञ्चमेन इति पञ्चाक्षरामिति पञ्चाक्षरां पङ्क्तिम् इति किं षष्ठेन इति शतवर्गोन इति किं सप्तमेन इति सप्तपदानि सप्तापदां षट्टमे इति किम् अष्टमेन इति अष्टाक्षरामित्यष्टाक्षरां गायत्रीमिति किं नवमेन इति त्रिपदवित्रिवेदनं स्तोमम् इति किं दशमेन इति दशाक्षरामिति दशाक्षरां विराजति विराजम् इति किम् एकादशेन इति एकादशाक्षरामित्येकादशाक्षरां कृष्णुभम् इति किं द्वादशेन इति द्वादशाक्षरामिति द्वादशाक्षरां जगतीम् इति एतावतु वै अस्ति यावतु एततु यावतु एता अस्ति ततु येषां वृन्दे
इति गृहापतेः पातु भवति पशवः वै इति छन्दः माह अन्नं महाव्रतमिति महाव्रतं यत् उपरिष्टात् छन्दो मानामिति छन्दः मानां महाव्रतमिति महाव्रतं कुर्वन्ति पशुषु चायेव अन्नाद्यैत्यन्नाद्ये च प्रतीति तिष्ठन्ति आदित्याः अगामयन्ता उभयोः लोकयोः ऋद्भुयामा इति ते एतं चतुर्दशरात्रमिति चतुर्दशरात्रम् अपश्यन्नूतम् एति अहरन्नूतेन अयजन्ता ततः वै ते उभयोः लोकयोः आत्मवन्नु च अमुष्मिन्नु च ये एतं विद्वागं सह चतुर्दशरात्रमिति चतुर्दशरात्रम् आसते उभयोः एव लोकयोः ऋद्भवन्ति अस्मिन् च अमुष्मिन्नु च चतुर्दशरात्र इति चतुर्दशरात्रः सप्ताग्राम्याः ओषधयः सप्ता आरण्याः उभयेषाम् अपरुध्यायित्यवारुध्यै यतु पराचीनानि पृष्ठानि भवन्ति एवातैः लोकम् अभीति जयन्ति प्रतीचीनानि पृष्ठानि भवन्ति इमम् एवातैः लोकम् अभीति जयन्ति त्रयस्त्रिगुंशाविति त्रयः त्रिगुंशौ मध्यतः स्तोमौ भवतः साम्राज्यमिति साम्राज्यम् एव गच्छन्ति अधिराजा इत्यधिराजौ भवतः अधिराजा इत्यधिराजाः एव समानानां भवन्ति अतिरात्रा इत्यधिरात्रौ अभितः भवतः परिगृहीत्यादि परिगृहीत्यै विष्णुरिति चक्रमे त्रेधानि दधे पदम् समूढमस्य पादं सुरे त्रीणि पदानि चक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिवीव चक्षुरा ततम् तद्विप्रासो विपञ्जपो जागृवागुं सस्समिन्धते विष्णोर्यत्परमं पदं पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्।